वन्दे सिन्दूरवर्णाभं लोहिताम्बरभूषितं रक्ताङ्गरागशोभाढ्यं शोणापुच्छं कपीश्वरम् भजे समीरनन्दनं सुभक्तचित्तरञ्जनम् दिनेशरूपभक्षकं समस्तभक्तरक्षकम् सुकण्ठकार्यसाधकम् विपक्षपक्षबाधकम् समुद्रपारगामिनं नमामि सिद्धकामिनम् सुशङ्कितं सुकण्ठभुक्तवान् हियोहितम् वचस्त्वमाशु धैर्यमाश्रयात्र वो भयम् कदापि न इति प्लवङ्गनाथ भाषितम् निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयर सुदीर्घबाहुलोचनेन पुच्छगुच्छशोभिना भुजद्वयेन सोदरी निजासयुग्ममास्थितौ कृतौ हि कोसलाधिपौ कपीशराजसन्निधौ विदहजेशलक्ष्मणौ समे शिवं करोत्वरम् सुशब्दशास्त्रपारगं विलोक्य रामचन्द्रमा कपीशनाथ सेवकं समस्तनीतिमार्गगम् प्रशस्य लक्ष्मणं प्रति प्रलम्ब बाहुभूषितः कपीन्द्रसख्यमाकरोत् स्वकार्यसाधकः प्रभुः प्रचण्डवेगधारिणं नगेन्द्रगर्वहारिणं फणीशमातृगर्वहृदृशास्य वासनाशकृत् विभीषणेन सख्यकृत् विदेहजातितापहृत् सुकण्ठकार्यसाधकं नमामि यातुधतकम् नमामि पुष्पमौलिनं सुवर्णवर्णधारिणं गदायुधेन भूषितं किरीटकुण्डलान्वितं सुपुच्छगुच्छतुच्छलङ्कदाहकं सुनायकं विपक्षपक्षराक्षसेन्द्र सर्ववंशनाशकं रघुत्तमस्य सेवकं नमामि लक्ष्मणप्रियं दिनेशवंशभूषणः समुद्रिका प्रदर्शकं विदेहजातिशोकतापहारिणं प्रहारिणं सुसूक्ष्मरूपधारिणं नमामि दीर्घरूपिणम् स्वदात्मजेन भास्वता त्वया कृता महासहायता यया द्वयोर्हितं व्यभूत् स्वकृत्यतः सुकण्ठ आपतारकां रघुत्तमो विदेहजान् निपात्य वालिनं प्रभुस्ततो दशाननं खलम् इमं स्तवं कुजह्नियः पठेत् सुचेतसा नरः कपीशनाथ सेवको भुनक्ति सर्वसम्पदः अवङ्गराजसत्कृपाकटाक्षभाजनः सदा न शत्रुतो भयं भवेत् कदापि तस्य नुस्त्विह नेत्राङ्गनन्दधरणी वत्सरेणङ्गवासरे लोकेश्वराख्यभट्टेन हनुमत्ताण्डवं कृतम् शङ्कितं सुकण्ठभुक्तवान् हियोहितम् वचस्त्वमाशु धैर्यमाश्रयात्र वो भयम् कदापि न इति प्लवङ्गनाथ भाषितम् निशम्य वानराधिनाथ आपशं तदा स रामदूत आशयर सुदीर्घबाहुलोचनेन पुच्छगु